शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्यः पारिषाद्यः परं शतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासावशिष्टनप्तारां शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने तदैकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरं शान्तनवं पुनरेवाभ्यभाषतः। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं व्यापेकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषस्ततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन्नमस्यश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतममोतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरचेन्नरः सदा परमय्यो महत्तेजः परमय्यो महत्तपः परमय्यो महद्ब्रह्म परमय्यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रदन्नास्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशूद्भवो बीजं शक्तिर्देवकीनन्दनः। त्रिसामा हृदयं तस्य शान्तर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपं दैत्यानां नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजम् देवकीनन्दनः स्पृष्टेति शक्तिः उद्भवक्षोभणो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रीति कीलकं शारङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामगासामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामा जपे पारायणे विनियोगः। विश्वं विष्णुर्वषट्कारो इत्याङ्गुष्ठाभ्यां नमः। अमृतांशूद्भवो भानुरिति तर्जनीभ्यां नमः। ब्रह्मण्यो ब्रह्मकुद्ब्रह्मेति मध्यमाभ्यां नमः। सुवर्णबिन्दुरक्षोभ्य इति अनामिकाभ्यां नमः। निमिषो निमिषस्वग्रीति कनिष्ठिकाभ्यां नमः। रथाङ्गपाणिरक्षोभ्य इति करतलकरपृष्ठाभ्यां नमः। सुरतः सुमुखः सूक्ष्म इति ज्ञानाय हृदयाय नमः। सहस्रमूर्तिः विश्वात्मा इति ऐश्वर्याय शिरसे स्वाहा। सहस्रार्चिः सप्तजिह्म इति शक्त्यै शिखायै वषट्। त्रिसामा सामगः सामेति बलाय कवचाय हुम्। रथाङ्गपाणिरक्षोभ्य इति नेत्राभ्यां वौषट्। शाङ्गधन्वा गदाधर इति वीर्याय हस्त्राय फट् ऋतुसुदर्शनकाल इति दिग्बन्धः। ध्यानम् क्षीरोधन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरीनलिनगदशङ्कपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशः शिरद्धौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तःस्थं यस्यं विश्वं सुरनरकगोगिगन्धर्वैदैत्ये चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमेशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साकं कौस्तुभोद्भसिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णु वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सपीठविण्डलं सकीटमुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुकं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताङ्क्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यमाभ्यां सहितकृष्णमाश्रये। हरिः ॐ। विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतरुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषसाक्षी क्षेत्रज्ञेक्षर एव च योगयोगविदान्नेता प्रधान पुरुषेश्वर नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्ताणुभूतादिनिधिरव्ययः सम्भवो भावनो भर्तप्रभवः प्रभुरीश्वरः स्वयंभूशम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धातो विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमरप्रभुः विश्वकर्मा मनुस्पष्टस्तविष्टस्तविरो ध्रुवः अग्राह्यः शाश्वतो कृष्णो लोहिताक्षप्रतर्दनः प्रभुस्तस्त्रिककुब्धामं पवित्रं मङ्गलं परम् ईशानप्राणदो प्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षा कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्या समाता संमितः समः अमोघा पुण्डरीकाक्षो रुषकर्मा रुषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवः अमृतः शाश्वतस्ताणुर्वराराहो महातपः सर्वगा सर्वविद्भानुर्विश्वक्सेनो जनार्दना वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कवी लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृतकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्ट्रश्चतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः शुचिरूर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देशवपुः श्रीमान् मेयात्मा महात्रिदृक्। महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युक्सर्वदृक्सिंहा सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषः स्वग्रीवाचस्पतिरुधारदी। अग्रणी ग्रामणी श्रीमान् न्यायानेता समीरणः। सहस्रमूर्धविश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहं संवर्तको वह्निरनिलो धरणीधरः। सुप्रसादप्रसन्नात्मा विश्वदृग्विश्वभुग्विभू। सत्कर्ता सत्कृतः साधुश्जह्नुन्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्युचि। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। ऋषाहि ऋषभो ऋष्णुर्ऋषपर्वो ऋषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुबुधो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैपरूपबृहद्रूपः शिपिविष्टप्रकाशनः। ओजस्तेज्युतिधरः प्रकाशात्मा प्रतापनः। रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रभास्करद्युतिः। अमृतांशूद्भवो भानुशशबिन्दुः सुरेश्वरः। औषधं जगतः सेतु सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथः पवनः पावनो नलः। कामः कामहृत्कान्ता कामः कामप्रदप्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित्। इष्टो विशिष्टश्चेष्टा शिखण्डी नहुषोरुषा। क्रोधः क्रोधहत्कर्ता विश्वबाहुर्महीधरः। अच्युतप्रथितः प्राणप्राणदो वासवानुजः। अपां निधिरदपानप्रमत्तप्रतिष्ठितः। स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः। वासुदेवा बृहन्बरादिदेवः पुरन्दरः। अशोकस्तारणः सारः शूरः शौरिर्जनेश्वरः। अनुकूलः शतावर्ती पद्मी पद्मनिभेक्षणः। पद्मो नाभारविन्दाक्षा पद्मगर्भः शरीरभृत्। महार्दिरुद्रो रुद्धात्मा महाक्षो गरुडध्वजा। अतुलो शरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवानमिताशनः। उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहा। व्यवसायो व्यवस्थाना संस्थानस्थानदो ध्रुवः। परर्दिः परमस्पष्टतुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नः। वीरः शक्तिमतां श्रेष्ठा धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राणप्राणदः प्रणवः पृथुः। हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः काला परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम्। अर्थो नर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूधर्मयूपो महामकः। नक्षत्री नेमिर्नक्षत्री क्षमक्षामः समीहनः। यज्ञो युज्यं महेज्यश्च कृत्रिं सत्रं सताङ्गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुरतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विधारणः। स्वापनस्तवशो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मकृद्धर्मकृद्धर्मी सदसत्करमक्षरम्। अविज्ञाता सहस्राशुर्विधाता कृतलक्षणः। गभस्तीनेमि सत्त्वस्ता सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतः सोमः पुरुजित्पुरुषत्तमः। विनयो जय सत्या सन्धो दाशार्हा सत्त्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः। अम्भो निधिरधन्तात्मा महोदधिशयोऽन्तकः। अजो माहारस्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्यो कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदिः। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेदः साङ्गोश्चितः कृष्णो दृढसङ्कर्षणोच्युतः। वरुणो वारुणो रुष्कः पुष्कराक्षो महामनः। भगवान् भगहानन्दी वनमाली हलायुधा। आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः। सुधन्वा कण्डपरशुर्दारुणो द्रविणप्रदः। त्रिवस्पृक् सर्वदृग्वासो वाचस्पतिरयो निजः। त्रिसामा सामगः साम निर्माणं भेषजं विशुक्। सन्न्यासकृच्चमो शान्तो निष्ठः शान्तिः परायणम्। शुभाङ्गः शान्तिदस्पृष्टः कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता ऋषभाक्षो ऋषप्रियः। अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवा। श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीरः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविवाहनः। श्रीधरः श्रीकरः श्रेया श्रीमान् लोकस्त्रयाश्रयः। स्वक्षः स्वङ्गः शतानन्दो नन्दिर्ज्योतिगणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्ति चिह्न संशया। उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। आर्चिष्मानार्चितः कुम्भो विशुद्धात्मविशोधनः। अनिरुद्धो प्रतिरतः प्रद्युम्नोमितविक्रमः। कालनेमिहा वीरः शौरिः शूरजनेश्वरः। त्रिलोकात्मा त्रिलोकेश केशवा केशिहा हरिः। कामदेवः कामपालः कामी कान्तकृतागमः। अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्मा ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्ञ महायज्ञो महाहविः। स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोत्रारणप्रिया। पूर्णपुरयिता पुण्यपुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेदा वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहवी। सद्गतिः सत्कृति सत्ता सद्भूति सत्परायणः। शूरसेनो यदुश्रेष्ठा सन्निवासः सुयामुनः। भूतवासो वासुदेव सर्वासु निलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तर्मूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः। एको नैकः समं कङ्किं यत्तत्पदमनुत्तनम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। वीरः विषमः शून्यो घृताशीरलश्चला। अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक्। सुमेधा मेधजो धन्य सत्यमेधाधराधरः। तेजोरुषोदितिधरा सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमा। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरो सुन्दो रत्ननाभः सुलोचनः। अर्गो वाजसनशृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः। अमृतांशोऽमृतवपो सर्वज्ञः सर्वतोमुखः। सुलभः सुरतः सिद्धश्चतुर्चित्तद्युतापनः। न्यग्रोधोदुम्बरश्वत्तश्चाणूरान्ध्रनिषोदनः। सहस्रार्ती सप्तजिह्वा सप्तैदा सप्तवाहनः। अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशनः। अणुर्बृहत्कुशस्थूलो गुणभृन्निर्गुणो महान्। अद्रुतस्वधृतः स्वास्य प्राङ्वशो वंशवर्धनः। भारभृत्कथितो योगी योगीशः सर्वकामदः। आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः। धनुर्धरो दण्डो धर्मो दमयिता दमः। अपराजितः सर्वसहो नियता नियमो यमः। सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः। अभिप्राय प्रियाहोर्हा प्रियकृत्प्रीतिवर्धनः। विहाय सगतिर्ज्योति सुरुचिर्हृतभुग्विभुः। रविर्विरोचना सूर्या सविता रविलोचना। अनन्तो हुतभोक्तासो सुखदो नैकजोऽग्रजः। अनिर्विण्ण सदामर्षि लोकाधिष्ठानाभूतः। सनात्सातनमः कपिलः कपिरव्ययः। स्वस्तिदः स्वस्ति कृस्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दातिगा शब्दसः शिशिरः शर्वरीकरः। अक्रूरपेशलो दक्षो दक्षिणाक्षमिणाम्बरः। विद्वत्तमो वीतवयं पुण्यश्रवणकीर्तना। उत्तराणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीजितमनुर्व्यापः। चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जनजन्माधिर्भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पः सप्रजागरः। ऊर्ध्वगः सत्पताचारा प्राणदा प्रणवापणः। प्रमाणं प्राणनिलयं प्राणभृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युरजातिगा। भूर्भुवः सस्तरुस्तारा सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः। यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नाद एव च। आत्मयोनि स्वयं जातो वैकानसामगायनः। देवकीनन्दनस्पृष्ठा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः। तथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। श्रीसर्वप्रहरणायुध ॐ नम इति। वनमाली गदी शारङ्गी शङ्की चक्री च नन्दकी। श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। श्रीवासुदेवोऽभिरक्षतु ॐ नम इति। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यनामशेषेण प्रकीर्तितं। या इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवा। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्योदनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्मर्मर्थार्थी चार्थमाप्नुयात्। कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमान् या सदोत्थाय शुचिसद्गतमानसः। सहस्रं वासुदेवस्य नाम्नां एतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं याति प्राधान्यमेव च। अचलां श्रियाप्नोति श्रेयः प्राप्त्योऽनुत्तमम्। नाभयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति। भवत्यरोगो द्युतिरां बलरूपो गुणान्वितः। सहस्रं वासुदेवस्य नाम्नामेकत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलां याति प्राधान्यमेव च। अचलां श्रियाप्नोति श्रेयः प्राप्त्योऽनुत्तमम्। नाभयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगो द्युतिरां बलरूपगुणान्वितः। रोगर्तो मुच्यते रोगाद्बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्म याति ब्रह्म सनातनम्। नावासुदेवभक्तानाशुभं विद्वते क्वचित्। जन्म मृत्युरजवादिभयं नैवोपजायते। इमं स्तवमदीयान श्रद्धा भक्तिसमन्वितः। विजेतात्मा सुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्यौ सचन्द्रनक्षत्राकं दिशा भूर्महोदधि। वासुदेवस्य वीर्येण विद्रुतानि महात्मनः। ससुरासुरगन्धर्वं सयक्षरोगराक्षसं जगद्वसे वर्ततेजं कृष्णस्य चराचरम्। इन्द्रियाणि मनोबुद्धिः तत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहुं क्षेत्रं क्षेत्रज्ञ एव च सर्वगामनाचारा प्रथमं परिकल्पते। आचारप्रभवो धर्मा धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवा जङ्गमा जङ्गमं चेदं जगन्नारायणोद्भवम्। योगज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदः शास्त्राणि विज्ञानं एतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकोऽन्वाप्य भूतात्मा भुङ्क्ते विषग्भुवया। इवं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम्। पठेद्य इच्छेत् पुरुषश्रेयः प्राप्तुं शिखानि च। विश्वेश्वरमजं देवं जगतं प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवम्। ॐ नम इति। अर्जुन उवाच। पद्मपत्रविशालाक्षा पद्मनाभो सुरोत्तमा भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच। यो मा नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशय स्तुत एव न संशय। ॐ नम इति। व्यास उवाच। वासनद्वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु त। ॐ नम इति। पार्वत्युवाच। केनोपायेन लघुनां विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन। ॐ नम इति। ब्रह्मोवाच। नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटे युगधारिणे नमः। श्रीसहस्रकोटियुगधारिणे नम। ॐ नम इति। सञ्जय उवाच। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच। अनन्याश्चिन्तयन्तो मा यर्वेपायुपासते देशाभियुक्तानां योगक्षेमं महाम्यहम्। परित्राणाय साधूना विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्था विषण्णा शिथिलाश्चा भीता घोरेषु च व्याधिषु वर्तमानः सङ्कीर्तनारायणशब्दात्रं विमुक्तदुःखो सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणेति समर्पयामि। ॐ शान्ति शान्ति शान्तिः।